श्रीमते रामानुजाय नमः। यत्पदाम्भोरुद्यान विध्वस्ताशेषकल्मषः वस्तुताम् उपयातोऽहम् यामुनेयं नमामि तम् कान्तस्ते पुरुषोत्तमः फणिपतिः शय्यासनं वाहनं वेदात्मा विहगेश्वरो यवनिका माया जगन्मोहिनी ब्रह्मेशादिसुरव्रजः सदयिताः त्वद्दासदासीगणः श्रीरित्येव च नामते भगवति ब्रूमः कथं त्वां वयम् यस्यास्ते महिमानमात्मनैव त्वद्वल्लभोऽपि प्रभुः नालं मातुमियत्तया निरवधिं नित्यानुकूलं स्वतः तां त्वां दास इति प्रपन्न इति च स्तोष्याम्यहं निर्भयः लोकैकेश्वरि लोकनाथदयिते दान्ते दयान्ते विदन् ईषत्वत्करुणा निरीक्षणसुधा सन्दुःक्षणाद्रक्ष्यते नष्टं प्राक् तदलाभतस्त्रिभुवनं सम्प्रत्यनन्तोदयं श्रेयो नः ह्यरविन्दलोचनमनः कान्ताप्रसादादृते संसृत्यक्षरवैष्णवाध्वसुनृणां सम्भाव्यते कर्हिचित् शान्तानन्तमहाविभूतिपरमं यद्ब्रह्मरूपं हरेः मूर्तं ब्रह्म ततोऽपि तत्प्रियतरं रूपं यदत्यद्भुतं यान्यन्यानि यथा सुखं विहरतो रूपाणि सर्वाणि तानि आहुः स्वैरनुरूपरूपविभवैः गाढोपगूढानि ते आकारत्रयसम्पन्नाम् अरविन्दनिवासिनीम् अशेषजगदीशित्रीं वन्दे वरदवल्लभाम् ॐ भगवन्नारायणाभिमतानुरूपस्वरूपरूपगुणविभवैश्वर्य शीलाद्यनवधिकातिशयासङ्ख्येयकल्याणगुणगणाम् पद्मवनालयां भगवतीं श्रियं देवीं नित्यानपायिनीं निरवध्यां देवदेवदिव्यमहिषीं अखिलजगन्मातरम् अस्मन्मातरम् अशरण्यशरण्याम् अनन्यशरणः शरणमहं प्रपद्ये यत्पदाम्भोरुद्यान विध्वस्ताशेषकल्मषः वस्तुतामुपयातोऽहं यामुनेयं नमामि तं श्रीमते यामुनमुनये नमः श्रीमते रामानुजाय नमः श्रीमते वरवरमुनये नमः श्रीयतिराजदास गुरुपरम्परायै